వెల్కమ్ టు ఈపీజీ పాఠశాల. ఈపీజీ పాఠశాలాयाः कृते हार्दिकं स्वागतं व्याहरामि. अहं डाक्टर् एस्.टी.के रङ्गाचार्युलु आन्ध्रदेशात् आगतः. तत्र च राजमहेन्द्रनगरे संस्कृतकलाशालायाः प्राचार्यपदवीं निरूह्य निवृत्तः. अद्य तावत् सर्वतन्त्रस्वतन्त्रस्य भट्टोजिदीक्षितमहोदयस्य वैयाकरणमतोन्मज्जननामिकाकारिकाग्रन्थस्य व्याख्यानभूते कौण्डभट्टकर्तृके भूषणसारग्रन्थे मुख्यांशाः प्राभाकरमतपरिशीलनम्, अनन्तरं कर्तृत्वलक्षणम्, एवं सकर्मकत्व अकर्मकत्व विवेचनं, तथैव कृञिधातोरपि फलव्यापार उभयवाचकत्वम्, एवं सविषेकधातूनां फलवाचकत्वञ्च, तथैव क्रियादीनां सविषेकधातूनां कर्मवद्भावस्य प्रवृत्तिः इत्येवं पाठयामि. आदौ प्राभाकरमतस्वरूपं. मीमांसकानां प्राभाकरादीनां मते कार्याभिधायि लिंगादिष्वेव, नाम लिंगुलोत्तव्यप्रत्ययान्तेष्वेव भावना वाच्या इति तेषां नियमः. मीमांसकसमयः तथा वर्तते. यथा सोमेन यजेत, उद्भिदा यजेत पशुकामः, स्वाध्यायो अध्येतव्यः, आरः सन्ध्यामुपासीत इत्यादावेव भावनावाच्य. यतोहि येषु वाक्येषु यजेत यजेत अध्येतव्यः उपासीत इत्येवं विधिः वर्तते. तद्बोधक तिङन्तपदप्रयोगात् तत्रैव आख्यातेन भावना अभिधीयते. तादृश लिङ्गलोत्तव्यप्रत्ययान्ताः यत्र न सन्ति तत्र भावनायाः वाच्यत्वमेव नास्ति. यथा पचति गच्छति इत्यादि लीडाद्यन्त्यस्तरे प्रकृतिभागे वा अथवा प्रत्ययभागे वा भावनावाच्येव न, तत्र लिङ्गलोत्तव्यप्रत्ययान्ताः न सन्ति खलु. पचति गच्छति इति केवल लडन्तप्रयोगः एव, तत्र विधित्वं नास्ति. अतः भावनायाः वाच्यत्वमेव नास्ति. परन्तु फलमात्रं धात्वर्थः. कालः संख्या च आख्यातार्थः. तर्हि कारकाणाम् अन्वयः कुत्र? व्यापारस्य धात्वर्थत्वाभावे अन्वयः कुत्र कारकाणाम् इति चेत् धात्वर्थफले एव अन्वयः. एवञ्च सर्वेषां कारकाणां भावनायाम् अन्वयः, कारकान्वयस्तु धात्वर्थे एव. चैत्रः पचति रथो गच्छति इत्यादौ स्वजनककृतिमत्ताश्रयत्वादि संसर्गेण प्रथमान्तार्थे अन्वयः इति नैयायिकैरुक्तं. निरुक्तसम्बन्धेन विक्लित्यमांश्चैत्रः गमनाश्रयः रथः इत्येवं बोधः जायते. पचति इत्यस्य पाकं करोति इति विवरणं. तत्र विवरणवाक्ये यत्नार्थककरोति न विवरणस्य दृश्यमानत्वात् संसर्गलब्धौ अर्थौ आदायैव इति वक्तव्यम्. एतादृशे प्राभाकरमते
स्वतंत्रः कर्ता इति भगवतः पाणिनेः अनुशासनविरोधः प्रसज्यते। यतो हि धातुर्धव्यापाराश्रयः कर्ता इति स्वतंत्रः कर्ता इति सूत्रात् अवगम्यते। प्रकृतिभागे वा प्रत्ययभागे वा व्यापारवाच्यत्वाभावे तर्हि स्वतंत्रः कर्ता इत्यनुशासनस्य वैयर्थ्यं स्यात्। अनुशासन निर्देशस्य अनुपपत्तिश्च। एवं कर्तृविशुद्धं कर्म इति भगवतः पाणिनेः अनुशासनात् धातुर्धफलाश्रयं नाम धातुर्धव्यापारजन्यफलाश्रयं ये तु तत्तु कर्म इति बोध्यते। व्यापारस्य धातुर्धत्वाभावे तु तत्र कर्मत्वं दुर्वचमेव। व्यापारजन्य फलाश्रयं खलु कर्म। व्यापारस्य धातुर्धत्वाभावे कर्मत्वमेव दुर्वचम्। चैत्रस्तण्डुलं पचति इत्यादौ फलव्यापारयोः उभयोरपि धातुर्धत्वेन चैत्रस्य कर्तृत्वं। तज्जन्यफलाश्रयत्वेन तण्डुलस्य कर्मत्वं सिद्ध्यति। चैत्रो अस्ति, चैत्रो भवति इत्यादि अकर्मकधातुस्थलेपि धातुर्धव्यापाराश्रयत्वेन धातुर्धफलाश्रयत्वेन च कर्तृकर्मसंज्ञयोरुभयोरपि प्राप्तापि आकडारादेका संज्ञा इति अनुशासनात् एकैव संज्ञा एका संज्ञा या परानवकाशा च इति नियमात् परया कर्तृसंज्ञया कर्मसंज्ञाया बाधः वक्तुं शक्यते। प्राभाकर्मतरीत्या धातुर्धव्यापारस्य वाच्यत्वाभावे तदा परमार्थं धात्वर्थ इत्युक्तत्वेन चैत्रस्य कर्मसंज्ञा दुर्वारेव। व्यापारस्य भावे तादृशव्यापाराश्रयस्य व्यापाराश्रयत्वेन कर्तृत्वाभावात् परया कर्तृसंज्ञया बाधा इति वक्तुं न शक्यते। अतः कर्मसंज्ञा दुर्वारा। तत्तद्विभक्त्युत्पत्तौ तत्तत्संज्ञाया एव नियामकत्वात्। यद्यपि धातुर्धव्यापाराश्रयत्वं कर्तृत्वम् इति स्वाश्रयमर्यादया लभ्यते, किन्तु इतर अनधीनः सन् कारकान्तरव्यापारः यदधीनः स स्वतन्त्रः। नाम चैत्रस्तण्डुलं पचति इत्यादौ चैत्रनिष्ठभूत्कारादिव्योपव्यापारः इतर अनधीनः एवं कारकान्तरनिष्ठव्यापारः चैत्र अधीनश्च एवञ्च इतर अनधीनत्वेन कारकान्तरव्यापारः यदधीनः स एव स्वतन्त्रः। तदेव उक्तं धात्वर्धीयकारकसमुदायप्रवृत्तिनिवर्तकत्वं स्वातन्त्र्यमिति। यथा चैत्रः काष्ठैः स्थाल्यां तण्डुलं पचति इति वाक्यं वर्तते खलु। तत्र कारकान्तरनिरपेक्षत्वेन पचनक्रियायां प्रवर्तकत्वं चैत्रे वर्तते। चैत्रः स्वनिष्ठव्यापारे स्वतन्त्रः, इतर अनधीनः। तथा काष्ठादिकारकान्तर प्रवृत्तिनिवर्तकत्वं नाम काष्ठादिषु ज्वलनरूपव्यापारः वर्तते, परन्तु काष्ठानां स्वातन्त्र्यं नास्ति। तत्र ज्वलनं तावत् चैत्राधीनः। यदि चैत्रस्य इच्छा वर्तते तदा ज्वलनं सम्भवति काष्ठादिषु। एवञ्च स्वनिष्ठव्यापारे अस्वातन्त्र्यं काष्ठादीनां। कुतः? चैत्राधीनत्वात्। तथैव जलरूपव्यापारात् निवृत्तिरपि न काष्ठाधीनः। सादृशनिवृत्तिरपि चैत्राधीनैव इति काष्ठादिकारकान्तरप्रवृत्तिनिवर्तकत्वं च चैत्राधीनत्वात्
सर्वथा स्वातन्त्र्यं क्षेत्रे वर्तते इति तस्य कर्तृसंज्ञा विहिता भगवता पाणिनिना। अतः क्षेत्रो अस्ति, क्षेत्रो भवति इत्याद्यकर्मकस्थलेपि फलाश्रयत्वेन प्राप्ताया कर्मसंज्ञायाः निरुक्तरीत्या परया कर्तृसंज्ञा बाधा तु न चैत्रस्य कर्मसंज्ञापत्तिः। एतादृशरीत्या कर्मसंज्ञावारणो प्राभाकर्मते नास्ति। यतः तत्र व्यापारस्य धातुर्धत्वाभावात् व्यापाराश्रयस्य कर्तृसंज्ञायाः वक्तुम् अशक्यत्वेन परया कर्तृसंज्ञया बाधकल्पनम् असम्भवयेव। अतः तस्मिन् मते कर्मसंज्ञापत्तिः दुर्वारा। वैयाकरणमते तावत् व्यापाराश्रयस्य कर्तृत्वेन तादृशकर्तृसंज्ञया बाधात् चैत्रस्य कर्तृसंज्ञेव न कर्मसंज्ञा। क्षेत्रः अस्ति, घटो भवति इति इत्यादि अकर्मकस्थले स्वेच्छाधीन प्रवृत्तिनिवर्तकत्वरूपस्वातन्त्र्यस्य अभावात् कर्तृसंज्ञाया अभावे तया कर्मसंज्ञाया बाधकत्वं दुर्वचं प्राभाकर्मते। एवमेव चैत्रो भवति, चैत्रः घटं भावयति, भावयति इति निजन्तरूपं भूधातोः निचि भावयति इति भवति। तत्र अकर्मकधातुस्थले सकर्मकधातुस्थले च प्राभाकर्मते अनुगतकर्तृत्वस्य वक्तुम् अशक्यत्वेन परया कर्तृसंज्ञया कर्मसंज्ञाया बाधातु इत्येवं बाधकल्पनायाः वक्तुम् अशक्यत्वेन च चैत्रादीनां कर्मत्वं दुर्वारमेव। चैत्रः भवति इति अन्यन्तस्थले, चैत्रः घटं भावयति अन्यन्तस्थलेपि कर्तुः चैत्रस्य कर्मसंज्ञापत्तिः। तादृशकर्मसंज्ञा वारणाय कर्तृसंज्ञा वक्तुं नैव शक्यते, प्राभाकर्मते। अतः चैत्रादीनां कर्मत्वं दुर्वारमेव। तस्मात् धातुर्व्यापारस्य वाच्यत्वं स्वीकार्यमेव। तर्हि किन्नाम सकर्मकत्वं, किन्नाम कर्मकत्वं, विषयविभागः कथं ज्ञातुं शक्यते इति शङ्का च जायते। तत्समाधानतया भगवता पाणिनिना भू एध स्पर्ध इत्येवं रीत्या धातुपाठः उपदिष्टः। तत्र के सकर्मकधातवः के अकर्मकधातवः इत्यवगन्तव्यं। स च विभागः धातुर्धव्यापारवाच्यत्व अङ्गीकारमन्तरा ज्ञातुं नैव शक्यते। यतो हि फलव्यापारयोरुभयोरपि यत्र एकाधिकरणवृत्तित्वं सः धातुः अकर्मकः। यथा चैत्रो अस्ति, घटो भवति इत्यादौ धातुर्धपरव्यापारयोरुभयोरपि एकाधिकरणवृत्तित्वं नाम धातुर्धपराश्रयत्वं चैत्रे वर्तते, धातुर्धव्यापाराश्रयत्वं च चैत्रे वर्तते। तादृशधातुः अकर्मकः इति ज्ञातुं शक्यते। चैत्रस्तण्डुलं पचति, चैत्रः घटं करोति इत्यादौ धातुर्धव्यापाराश्रयत्वं चैत्रे, धातुर्धफलाश्रयत्वं तण्डुले। एवं घटे च इति भिन्न अधिकरणवृत्तित्वेन सकर्मकोऽयं धातुरिति ज्ञायते। एवञ्च यत्र फलव्यापारयोः एकाधिकरणवृत्तित्वं तत्र अकर्मकत्वं नाम स धातुरकर्मकः। यत्र फलव्यापारयोः भिन्नाधिकरणवृत्तित्वं स धातुः सकर्मकः इत्येवं विभागः। एवञ्च धातुर्धपरव्यधिकरणव्यापारवाचकत्वं सकर्मकत्वं, धातुर्धपरसमानाधिकरणव्यापारवाचकत्वम् अकर्मकत्वम् इति शास्त्रतः विभागः ज्ञातुं शक्यते। फलमात्रं धात्वर्थः व्यापारस्तु न धात्वर्थः इति प्राभाकर्मते। व्यापारवाच्यत्वेन स विभागः नैव ज्ञातुं शक्यते एव।
अतः फलस्यैव व्यापारस्यापि वाच्यत्वं वक्तव्यम्। किंच कृञि धातोः सकर्मकत्व अनापत्तिश्च। यतो हि प्राभाकरमते करोतेः यत्नार्थकत्वेन यतिप्रयत्ने इतिवतु परस्थानीयत्वेन यत्नार्थककुञः सकर्मकत्व अनापत्तिः प्रसज्यते। एवमेव फलमात्रं धात्वर्थः इति प्राभाकरमते सर्वेषामपि धातूनां सकर्मकत्व अनापत्तिः व्यापारवाच्यत्व अनंगीकारादेव। किंतु धात्वर्थपराश्रयत्वेन सर्वात्मना अकर्मकत्वमेव स्यात्। यद्यपि असादिधातूनाम् अकर्मकत्वम् इष्टमेव, चैत्रो अस्ति, घटो अस्ति इत्यादि अकर्मकत्वम् इष्टमेव, नायं सकर्मकः धातुः। कुतः फलव्यापारयोः एकाधिकरणवृत्तित्वात्। अतः तादृश धातूनाम् अकर्मकत्वम् इष्टमेव, परन्तु तन्मते सकर्मकत्व अकर्मकत्व उभयव्यवहार अनुपपत्तिः। सकर्मक अकर्मक उभयव्यवहार अनुपपत्तिः दुर्वारा। पाणिनीये उदश्चरस्य कर्मकात् अकर्मकाच्च लक्कर्मणि च भावे च अकर्मकेभ्यः इत्यादिना धातूनां द्वैरास्येन निर्देशः भगवत्पाणिनेन आचार्यस्य नोपपद्यते। भावनायापि वाच्यत्व अंगीकारे तु तद्विभागः उपपद्यते। तस्मात् फलमात्रं धात्वर्थः। लडाद्यन्ते प्रकृतिभागे प्रत्ययभागे वा यत्किंचित् बोधनायाः अपि भावनायाः वाच्यत्वमेव नेति प्राभाकरमतौ सर्वथा आर्षवचनविरुद्धमेव। एवं रीत्या कृञि धातोरपि फलव्यापार उभयवाचकत्वम् अंगीकार्यम्। कृञि धातोः व्यापारमात्रं धात्वर्थः, फलन्तु कर्मप्रत्ययार्थः। एवं जानात्यादेरपि एवं सविषयकधातूनां फलवाचकत्वं नाङ्गीकृतं जरन्नैयायिकैः। नव्यास्तु फलव्यापारो धात्वर्थः, ज्ञाकुर्यादिविषये तु ज्ञानादिक्रिया मात्रं वाच्यं, फलं न वाच्यं, नापि कर्मप्रत्ययार्थः फलम्, अपि तु विषयत्वमेव तदर्थः। कर्मनिमित्तककार्यलाभाय सकर्मकत्वं तु भाक्तं नाम लाक्षणिकम् इति जरन्नैयायिकाः वदन्ति। वस्तुतः पाणिनीयरीत्या कृञि धातोरपि पचादिधातुवत् फलव्यापार उभयवाच्यत्वम् अंगीकार्यम्। अन्यथा व्यापारमात्रस्य धातुवाच्यत्वेन फलस्य अवाच्यत्वात् धात्वर्थफलव्यधिकरणव्यापारवाचित्वरूपसकर्मकत्वं न सिद्ध्येत्। तदा घटं करोति इत्यादौ सकर्मकत्व अनापत्तिः। तेन उदश्चरस्य कर्मकात् इत्यादीनि शास्त्राणि व्याकुप्येयुः। तत्र भगवता स्पष्टतया सकर्मकात् इति स्पष्टतया उक्तम्। एवं कृञः सकर्मकत्वं लक्षणे एव सिद्ध्यति इति यदुक्तं तदपि न। कृञि धातुः सकर्मकः इति व्यवहारस्य लोके सत्वात् कर्मनिमित्तककार्यलाभाय सकर्मकत्वं भाक्तम् इति सर्वथा अयुक्तमेव। यतो हि कृञि धातुः सकर्मकः इति लौकिकव्यवहारः न लाक्षणिकः। अस्तु वा लक्षणया निर्वाहः
इति चेत् घट क्रियते घटश्चैत्रेण इत्यादौ कर्मणि लकारः न सिद्ध्यति। लक्षणावृत्तिः बहुषु स्तरेषु बहुभिः शास्त्रकारैः आश्रीयते, परन्तु कार्यस्य प्रवृत्तिः नैव सिद्ध्यति। यथा गङ्गायां घोषः इत्यादौ तात्पर्य अनुपपत्य प्रवाहार्धकगङ्गापदस्य तीरे लक्षणा आश्रिता। लक्षणया तीरार्धकत्वनिर्वाहेपि, यतोहि प्रवाहार्धकत्वं तत्र गङ्गाशब्दस्य गङ्गाप्रवाहः इत्येव खलु, गङ्गातीरः इति वक्तुं नैव शक्यते। अभिधावृत्त्या तादृश अर्धकल्पनम् अयुक्तमेव खलु। अतः तत्र लक्षणा आश्रिता आलङ्कारिकादिभिः। एवञ्च लक्षणया तीरार्धकत्वनिर्वाहेपि तत्र स्नानादिकार्यं कर्तुं नैव शक्यते। व्यवहारमात्रोपयोगी न तु कार्योपयोगी। स्नानादिरूपकार्यस्य अशक्यत्वात् लक्षणया सकर्मकत्वनिर्वाहः नैव घटते। व्यवहारस्य लक्षणया निर्वाहेपि क्रिये एवमेव क्रियते घटश्चैत्रेण इत्यादौ कर्मणि लकारः कथं वा सिद्ध्यति। तस्मात् पचति पाकं करोति इति पाकानुकूला भावना, पाकानुकूला उत्पादना इत्येवं रूपेण विवरणम् अनुसृत्य फलव्यापारयोरुभयोरपि वाच्यत्वं स्वीकार्यमेव। न तत्र लक्षणावृत्तिः अयुक्तैव। किञ्च सविषयधातूनां ज्ञाकुर्यादीनां फलवाच्यत्वस्य अङ्गीकारे असाधारणं प्रयोजनं वर्तते। यथा क्रियादीनां न केवलम् उत्पत्त्यनुकूलव्यापार एव अर्थः, अपि तु उत्पत्तिरूपफलमपि अर्थः। उत्पत्तिरूपफलव्यधिकरणयत्नादिव्यापारः कुरीधातर्थः। न केवलं व्यापारः अपि तु फलमपि तत्र धातर्थः। यथा चैत्रः घटं करोति, अत्र उत्पत्तिरूपधातुर्धपराश्रित्वेन घटादीनां कर्मसंज्ञा। तत्सहितत्वरूपस्य स्वार्थफलव्यधिकरणव्यापारवाचित्वरूपस्य च सकर्मकत्वस्य क्रुयिधातोः अष्टतत्वेन क्रियते घटश्चैत्रेण इत्यादौ कर्मणि लकारः सिद्ध्यति। एवं रीत्या लकारसिद्धिरेव असाधारणं प्रयोजनं ज्ञाकुर्यादीनां फलवाच्यत्वस्य स्वीकारे। अपि च फलव्यापारयोः उभयवाचकत्वाङ्गीकारेणैव कर्मवद्भावः सिद्ध्यति। पाणिनीये अतिविचित्रा प्रक्रिया भगवता पाणिन्याचार्येण उपदिष्टाः। यथा सन्नन्तप्रक्रिया, ञङ्लुगन्तप्रक्रिया, नामधातुप्रक्रिया इत्येवं। तत्र अन्यतमा कर्मकर्तृप्रक्रिया। कर्तरि चैत्रः यथा प्रधानव्यापारः नाम स्वेच्छादीन प्रवृत्तिनिवृत्तिरूपव्यापारः विद्यते, अचेतनेषु काष्ठादिषु अन्याधीनतया प्रवृत्तिर्वा निवृत्तिर्वा तत्रापि व्यापारः अस्ति वा न वा। काष्ठादिनिष्ठव्यापाराणां चैतन्यनिष्ठव्यापाराधीनत्वात् तादृशनिवृत्तिः कर्तृधीना न तु काष्ठाद्यधीना। परन्तु सौकर्याद्यतिशयेन
यदा काष्ठादिनिष्ठव्यापारः प्रधानत्वेन विवक्षितः सव्यापारः चेतनिष्ठव्यापारः स च प्रधानो भवति। सामान्यतः चेतननिष्ठव्यापारे एव प्रवृत्तिः निवृत्तिः सम्भवति। अचेतनेष्वपि स्वस्वव्यापारः वर्तते। तादृशव्यापारे प्रवृत्तौ अचेतनादीनां स्वेच्छा नास्ति, अन्याधीन न तु स्वाधीन। अतः काष्ठादीनां काष्ठस्थाल्यादीनां तत्तद्व्यापारेषु प्रवृत्तिः कर्तृधीनत्वात् तत्र एवं वक्तुं नैव शक्यते। परन्तु सौकर्याद्योतनाय तत्तन्निष्ठव्यापार एव, नाम काष्ठादिनिष्ठव्यापारः स्थालीनिष्ठव्यापारः प्रधानत्वेन नाम धात्वर्थत्वेन यदा विवक्षा चेत् काष्ठादिनिष्ठव्यापार एव प्रधानो भवति। करणादीनां यदि कर्तृत्वेन विवक्षा तदा करणादीनां स्वातन्त्र्यं वर्तते, कर्तृत्वं च वर्तते। तन्निष्ठव्यापार एव प्रधानम्। एतत् सर्वं विवक्षातकारकाणि भवन्ति इति नियमम् अनुसृत्य, विवक्षातकारकाणि भवन्ति इति शाब्दिकसमयः, तदनुसृत्यैव एषा कल्पना उपदिष्टा भगवता पाणिन्याचार्येण। पचादीनां धातूनां यथा उत्पत्त्यनुकूलव्यापारार्थकत्वं तथैव कृञ्यादीनां सविषयधातूनामपि उत्पत्त्यनुकूलव्यापारार्थकत्वं वर्तते। तत्र विकृतिरूपं फलं तदनुकूलः भूतकालादिव्यापारश्च उभयमपि पचधातर्थः। फलाश्रयत्वेन ओदरादेः कर्मत्वं, व्यापाराश्रयत्वेन चैत्रादेः कर्तृत्वं। चैत्रः वादनं पचति इत्यादौ। तथा चैत्रः वादनं पचति इति प्रयोगः लोके प्रसिद्धः। एवमेव चैत्रः घटं करोति। तत्र सौकर्यातिशयद्योतनाय चैत्रनिष्ठव्यापारस्य अविवक्षा प्रधानधात्वर्थत्वेन अविवक्षा, ओदननिष्ठव्यापारस्य प्रधानधात्वर्थेन विवक्षा इति चेत् तर्हि ओदनस्य कर्तृत्वं सिद्ध्यत्येव। प्रधानव्यापाराश्रयस्य कर्तृत्वं, प्रधानव्यापारः ओदननिष्ठव्यापारो वा चैत्रनिष्ठव्यापारो वा। यदि चैत्रनिष्ठव्यापारः प्रधानव्यापारः इत्येवं विवक्षा तदा चैत्रस्य कर्तृत्वं न, तथा न ओदननिष्ठव्यापारस्यैव प्राधान्यो नाम प्रधानधात्वर्थः एवं विवक्षा क्रियते इति चेत् तन्निष्ठव्यापारस्य न ओदननिष्ठव्यापारस्य प्राधान्यात् ओदनस्यैव कर्तृत्वं सिद्ध्यति अस्मिन् कल्पने। अनया रीत्या कर्ता ओदनः तस्यैव कर्मकर्ता इति शास्त्रीयव्यवहारः। तदा पच्यते ओदनस्वयमेव इति प्रयोगः सिद्ध्यति। कर्तृनिष्ठव्यापारस्य प्राधान्ये चैत्रः ओदनं पचति इति प्रयोगः। तत्र चैत्रस्यैव प्राधान्यं प्रधानधातुर्धाश्यत्वात्। परन्तु ओदननिष्ठसौकर्यद्योतनौ यद्यभीप्सितौ तदा तन्निष्ठव्यापारस्य प्रधानव्यापारत्वेन विवक्षा चेत् तदा ओदनस्य कर्तृत्वेन ओदनः स्वयमेव पच्यते इति प्रयोगः लोके प्रसिद्धैव। तादृशप्रयोगस्य साधुत्व सम्पादनार्थं प्रामाणिकत्व
संपादनार्थं भगवता पाणिनिना कर्मकर्तृ कर्मवत् प्रक्रिया इति कर्मवद्भावः उपदिष्टः। नात्यन्तं पुरुषप्रयत्नं प्रज्वलनादिकम् अनपेक्ष्यैव तण्डुलेषु अवयवशैथिल्यं जायते इति सौकर्यातिशयन्नाम। वदननिष्ठसौकर्यातिशयद्योतनाय इत्यस्य को वा अर्थः? तत्र पुरुषप्रयत्नं वर्तते, सर्वदा पुरुषप्रयत्नस्य अपेक्षा नास्ति। एवं जलनादि व्यापारस्य अपेक्षा नातीव वर्तते, स्वल्पतया वर्तते। तर्हि तण्डुलेषु अवयवशैथिल्यं कथं जायते इति चेत् तण्डुलस्य श्रेष्ठत्वात् स्वल्पप्रयत्नेन तत्र अवयवशैथिल्यं जायते इति सौकर्यातिशयद्योतना एव एतादृश कर्मवद्भावप्रयोगः लोके प्रसिद्धः, तदेव शास्त्रे अनुशिष्टः। एवं क्रियते घटस्वयमेव। चैत्रः घटं करोति, तत्रापि घटनिष्ठव्यापारस्य प्रधानव्यापारतया विवक्षायां तस्यैव कर्तृत्वं। तदा क्रियते घटस्वयमेव इति प्रामाणिकप्रयोगः सिद्ध्यति। यत्र एककर्मकाः धातवः अकर्मकाः भवन्ति तेभ्यः भावे कर्तरि च लकाराः उत्पद्यन्ते। यदा भावे पच्यते ओदनेन, भिद्यते काष्ठेन, एककर्मकेषु कर्मणः कर्तृत्वविवक्षायां कर्तरि लकारे अयञ्च विशेषः भगवता पाणिन्याचार्येण अनुशिष्टः। कर्मवत्कर्मणा तुल्यक्रियः इति। तत्र कर्तरिशपु इति सूत्रात् कर्तरि इत्यनूर्तं प्रथमान्ततया तच्च विपरिणम्यते। तुल्या क्रिया यस्य सः तुल्यक्रियः कर्ता। सूत्रे क्रियायाः कर्मणा साधनेन तुल्यत्व असंभवात् कर्मशब्दः तस्थक्रियारक्षकः। यथा मञ्चाक्रोशन्ति इति वतु, तथा च कर्मस्थया क्रियया तुल्यक्रियः कर्ता कर्मवत् भवति इति सूत्रार्थः। एकरूपयोः क्रिययोः कर्तृकर्म अवस्थाभेदेन औपाधिकभेद आरोपेण तुल्यत्वम् उपपद्यते। अनेन सूत्रेण कर्मवद्भाव अतिदेशेन धातोः यक्प्रत्ययः स्यात्। भावकर्मवाचने सार्वधातुके परे इत्येतदर्थकस्य सार्वधातुके यकु इति सूत्रस्य प्रवृत्य यक् च सिद्ध्यति। यथा अनुभूयन्ते सुखं चैत्रादिभिः। अत्र भावी इति निजन्तधातोः कर्मणि लटि अनेन यकु। एवं भावे कर्मणि च लकारे तस्य भावकर्मणोः इति सूत्रेण आत्मनेपदं च सिद्ध्यति। चिप्पुनित्ये स्थाने चिण् आदेशे भावकर्मवाचने तशब्दे परे इत्येतदर्थकस्य चिण् भावकर्मणो इति सूत्रेण चिण् प्रत्ययः। एवं स्या सिच्चु सीयुट्टु तासिच्चु भावकर्मणोरुपदेशे अजनघादृश्याम्बा चिण्वदिच्छा इति सूत्रेण भावकर्मणोः गम्यमानयोः इडागमः स्यादीनाम् इति इडागमस्य सिद्ध्यति। एवं रीत्या कर्मवद्भावातिदेशेन पच्यते ओदनस्वयमेव इति प्रयोगः कर्मकर्तरि प्रयोगः उपपद्यते।
ओदनं स्वयमेव विक्लिज्यते इत्यर्थः। एवं अपाचि ओदन स्वयमेव, अपाचशाताम्, अपाचशता इत्यादि प्रामाणिका प्रयोगः सिद्ध्यन्त्येव। एवं कृञ्धातु प्रयोगे घटं करोति चैत्रः। अत्र कृञः उत्पत्तिव्यतिकरणव्यापारवाचित्वे व्यापार आश्रयत्वेन चैत्रस्य कर्तृत्वम्, उत्पत्तिरूपपर आश्रयत्वेन घटस्य कर्मत्वं च। घटनिष्ठव्यापारस्यैव कुर्याद्धत्वे तस्य कर्तृत्वे प्रकृतकर्मवद्भावातिदेशेन यगात्मनेपदयोः कृतयोः घटस्वयमेव इति प्रयोगः उपपद्यते। कर्मकर्तरि लादेशेन कर्तुरभिधानात् तु प्रथमा बोध्या। एवं करिष्यते घटः, अकारि घटः, तथा अकारिषाताम्, एवं अकारिषता इत्यादि प्रामाणिक प्रयोगेषु महर्षि वचनानुसारेण चिण्वदिटु चिण्णु आत्मनेपदं च इति प्रकृत अतिदेश सिद्ध्यर्थं कुरि धातोः उत्पादनार्थकत्वं स्वीकार्यं। कुर्यादीनां यत्नमार्थार्थकत्वे यत्नस्य घट आवृत्तितया यतः अचेतनत्वात् तत्र अतिदेशः प्रवृत्तिः। अपि च कुर्यः उत्पत्त्यवाचकत्वे दृश्यते घटश्चैत्रेण इत्यत्रैव क्रियते घटश्चैत्रेण इत्यत्रापि कर्मणि लकारसम्भवेपि दृश्येरिव कर्मकर्तरि यगात्मनेपदादिकं न सिद्ध्येत् यत्नस्य कर्मवृत्तित्वात्। कुर्यः उत्पत्तिवाचकत्वे कर्मकर्तर्यपि यगादिसिद्धिः। एवञ्च कुर्यः फलव्यापार उभयवाचकत्वम् अवश्यं स्वीकार्यमेव। एतावता अस्मिन् पाठे प्राभाकरमतम् एवं स्वतन्त्रकर्ता इत्यादिषु उत्तरबोधित कर्तृत्वलक्षणं, सकर्मकत्व अकर्मकत्व विभागः, तत्र पचादीनामेव कुर्यातोरिव फलव्यापार उभयवाचकत्वं, सवैषयिकधातूनां कुर्यादीनां फलवाच्यत्वस्य अङ्गीकारे असाधारणं प्रयोजनं, कुर्यादीनां कर्मवद्भावस्य प्रवृत्तिः इत्येते विषयाः अत्र विचारिताः एतावत्पर्यन्तम्।